गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुःसाक्षात्परब्रह्म तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः तस्मै श्री गुरवे नमः अवतारपुरुषविषये ईशानः डाक्टरं पश्यतु अस्मासु अहङ्कारः भवति इति कारणात् वयम् अधिकविश्वासवन्तः न भवेम काकभूषण्डिः आदौ आदौ श्रीरामचन्द्रः अवतारपुरुषः इति न अङ्गीकृतवान् अन्ते चन्द्रलोकदेवलोककैलासान् धावित्वा गतवान् चेदपि रामस्य बाणात् पलायनं कर्तुम् अशक्त्वा स्वयं तस्य शरणं गतवान् श्रीरामचन्द्रः तं गृहीत्वा गीर्णवान् तदा भूषण्डिः स्वः स्वस्य वृक्षे उपविष्टवान् इव तस्य भूषण्डेः अनुभवः अभवत् अनया रीत्या तस्य अहङ्कारः यदा सम्पूर्णतया गतः तदनन्तरं तेन अवगतं यत् श्रीरामचन्द्रः द्रष्टुं तु साधारणमनुष्यः किन्तु तस्य उदरस्य अन्तः समस्तब्रह्माण्डमेव अस्ति इति श्रीरामकृष्णः डाक्टर् सरकारम। सः अणुः अपि विभुः अपि इति एतावत् अवगन्तुं महते कष्टाय मनुष्यदेहधारणं कृत्वा भगवान् आगन्तुं न शक्नोति इति क्षुद्रबुद्धिभिः अस्माभिः कथं निश्चप् प्रचं वक्तुं शक्यते अस्माकम् अल्पमतिः सर्वशक्तस्य देवस्य सर्वं विषयं ग्रहीतुं शक्नोति वा यस्मिन् पात्रे केवलम् एकलीटर् दुग्धं गृह्यते तस्मिन् पात्रे चत्वारि लीटर् दुग्धं गृह्यते वा अतः एव ये भगवत्साक्षात्कारं प्राप्तवन्तस्सन्ति तेषां साधुमहात्मनां वाक्येषु विश्वासः स्थापनीयः साधवः सर्वदा भगवच्चिन्तने एव निरताः भवन्ति काकभूषण्डिकथायां तव विश्वासः अस्ति वा डाक्टर् सर्कारः परन्तु रामः अवतारपुरुषः इति अहं न अङ्गीकरोमि यतः वृक्षस्य पृष्ठतः स्वं गूहित्वा बाणप्रहारेण वालिं मारितवान् यत् तत् मानवसहजं न तु देवसहजम् गिरीशः महाशय एतादृशकार्यं केवलं भगवता एव शक्यते न तु मनुष्येण ईशानः डाक्टर सरकारम भवान अवतारम किमर्थम न अंगीकरोति इदमिदानीं भवान उक्तवान यत भगवानेव एतान सर्वां आकारान् सृष्टवानस्ति इति कारणात् तस्य अपि एकः आकारः अस्ति मनः सृष्टवानस्ति इति हेतोः सः निराकारः इति इदानीम् एकक्षणात् पूर्वं भवान् उक्तवान् भगवतः कार्यं किम् इति वदाम तेन सर्वं शक्यते इति श्रीरामकृष्णः भगवान् अवतरितुं शक्नोति इति विषयः एतेषां सैन्स् पुस्तके न लिखितमस्ति किल अतः एषः कथं विश्वसितुं शक्नोति सर्वे हसन्तः सन्ति एकां कथां शृणुत कदाचित् कश्चन स्वस्य मित्रम् अवदत् तस्मिन् अग्रहारे तस्य गृहं सीदत् पतति स्म यत् तत् अहं साक्षात् दृष्टवान् इति तस्य स्नेहितः प्राप्त आङ्ग्लविद्याभ्यासः सः अवदत् एकनिमेषं सहस्व अहं पत्रिकां दृष्ट्वा आगच्छामि इति पत्रिकायाम् अन्विष्टवान् सः विषयः तस्यां नासीत् तदा सः अवोचत् त्वं यद्वदसि तत् अहं न विश्वसिमि यतः सः विषयः पत्रिकायां न स्थापितः अस्ति इति सर्वे हसन्तः सन्ति गिरीशः डाक्टर् सर्कारम् श्रीकृष्णः भगवान् इति भवता अङ्गीकरणीयमेव सः केवलं मनुष्यः इति न वक्तव्यम् श्रीरामकृष्णः यः सरलः नास्ति तस्मिन् तावत् शीघ्रं भगवति विश्वासः न जायते भगवान् विषयासक्तेभ्यः दूरे तिष्ठति विषयबुद्धिः अस्ति चेत् हृदये संशयः भवति पाण्डित्यस्य अहङ्कारः